अवधानसंगमस्य तृतीये दिने भवतां समेषां हार्दं स्वागतं सुस्वागतं। तृतीयदिनस्य प्रथमसत्रस्य आरम्भः सम्प्रति भविष्यति। अस्य सत्रस्य सञ्चालकाः भवन्ति सांख्ययोगविभागस्य सहायकाचार्याः डॉक्टर तपन कुमार घड़ाई महोदयाः। तान् सम्प्रार्थे कृपया सत्रस्य अस्य सञ्चालनं कुर्वन्तु इति। तपन कुमार घड़ाई महोदयाः। ओं नमो वेंकटेशाय। पृथिस्सगंधा सरसः तथापः स्पर्शी च वायुः ज्वलितं च तेजः नभः सशब्दं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातं कुर्वन्तु सर्वे मम सुप्रभातं। गुरुः पिता गुरुः माता गुरुदेवो न संशयः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। मुखं करोति वाचालं पङ्गुलङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। सर्वेभ्यो नमो नमः। सभा सरस्वती नमः। अवधान संगम कार्यक्रमस्य तृतीय दिवसे वयं सर्वे उपस्थिताः सन्ति। दिनद्वये वयं बह्व्यः अवधानकलाः दृष्टवन्तः, ज्ञानं च प्राप्तवन्तः। इदानीं वयं सर्वे उत्सुकाः किमर्थमिति चेत् अद्य इदानीं किं भविष्यति इति। किमर्थम् इत्युक्ते इतः पूर्वं वयम् अवधानकलाप्रशिक्षणं यथा घण्टावादन अवधानकला, अवधानस्वरूपं किं, ताल अवधानं, गणित अवधानम् इत्यादयः दृष्टवन्तः, श्रुतवन्तः, ज्ञानं च प्राप्तवन्तः। अतः अस्माकं सर्वेषाम् उत्साहं वर्धयितुम् अद्यतन कार्यक्रमस्य इदानीं यत् सत्रं प्रचलिष्यति तस्य सत्रस्य ये अध्यक्षाः भवन्ति अस्माकं विश्वविद्यालयस्य शिक्षाशास्त्र विभागस्य आचार्याः भवन्ति, आचार्याः राधागोविन्द त्रिपाठी महाभागाः। तान् अहम् अनुरुन्धे कृपया वेदिकाम् अलङ्कुर्वन्तु इति। तथैव अस्य कार्यक्रमस्य मुख्य वक्तारूपेण ये आगतवन्तः ते भवन्ति अस्माकं सन्ति चाणक्य विश्वविद्यालयस्य एसोसिएट प्रोफेसर भवन्ति श्री रामकृष्ण पेजाथय महाभागाः। तान् अनुरुन्धे मञ्चम् अलङ्कुर्वन्तु इति। अद्यतन विषयः भवति व्हाट मेक्स एन एक्जेम्पलरी अवधानम, ए फ्यू ऑब्जर्वेशंस। अवलोकनम, अवधानम बा निरीक्षणं बा अवलोकन विधि। अवधानस्य निरीक्षणं कथं करिष्यन्ति, अवलोकनं च कथं करिष्यति, तस्य का विधि अस्ति, तस्मिन् प्रसंगे इदानीमेव चर्चा भविष्यति। अतः इदानीम् अयं कार्यक्रमः इदानीं यत् सत्रं चलति तत्र किं सामञ्जस्यं पश्यन्ति वा? किम् अस्ति चेत् इदानीम् अस्माकं सम्मुखे अध्यक्षरूपेण विराजमानाः सन्ति आचार्याः राधा गोविंद त्रिपाठी महाभागाः। तदनन्तरं मुख्य वक्तारूपेण ये उपस्थिताः ये सन्ति ते भवन्ति अस्माकं रामकृष्ण पेजातय महाभागाः। अत्र राधा गोविन्दः, तत्र रामकृष्णः। अनन्तरं सामञ्जस्यं पश्यन्तु, अस्य कार्यक्रमस्य ये संयोजकाः भवन्ति ते भवन्ति अस्माकं विश्वविद्यालयस्य शिक्षाशास्त्र विभागस्य आचार्याः सच्चिदानन्दमूर्ति महाभागाः। तर्हि राधा गोविन्दः, तदनन्तरं रामकृष्णः, तदनन्तरं सच्चिदानन्दः, तदनन्तरं तत्र
यूनिवर्सिटीतः रीसिहोड यूनिवर्सिटीतः आगतवन्तः संयोजकाः भवन्ति अस्माकं सम्पदानन्द महाभागाः। तर्हि सम्पदानन्दः, तदनन्तरं राधागोविन्दः, तदनन्तरं रामकृष्णः, सच्चिदानन्दः। पुनश्च तत्र अस्य कार्यक्रमस्य मुख्यपुरुधाः भवन्ति अस्माकं विश्वविद्यालयस्य कुलपतयः आचार्याः GSR रामकृष्ण मूर्तिमहाभागाः। तर्हि इदानीं सामञ्जस्यं पश्यन्तु। इदं सभास्थलम् इदानीं किं जातं न कृष्णमयं जातं, सम्पूर्ण कृष्णमयं। तदर्थम् एकं पद्यम् अहं कथयामि। पद्यं नाम अत्र किम् अस्ति इति चेत् मुरली मनोहर गोविंद दामोदर, मुरली मनोहर गोविंद दामोदर, नमामि कृष्णं नमामि कृष्णं, भजामि कृष्णं भजामि कृष्णम्। अपरमेकं सामञ्जस्यम् अस्ति। अस्य कार्यक्रमस्य अपि संयोजिकारूपेण सन्ति वैष्णवी मैडम महाभागाः। तर्हि एका प्रकृति अनेकः पुरुषः अत्र विद्यन्ते। एतदर्थमपि अस्य कार्यक्रमस्य महत्त्वं वर्तते। यद्वा भवतु, इदानीम् अस्माकं निकटे विद्यमानाः सन्ति अस्माकं विश्वविद्यालयस्य आचार्याः, शिक्षाशास्त्रविभागस्य आचार्याः, अध्यक्षाः भवन्ति अद्यतन कार्यक्रमस्य राधागोविन्द त्रिपाठी महाभागाः। ते इतः पूर्वं परीक्षा विभागे अपि कार्यं कृतवन्तः, स्वतन्त्र पदवीं प्राप्य एव कार्यं कृतवन्तः। अनन्तरं तेषां प्राधान्यम् अत्र अस्ति। इदानीम् अस्माकं विश्वविद्यालये छात्रकल्याण अध्यक्षाः एते भवन्ति। तर्हि अतः तेषां कृते मत्पक्षतः, कार्यक्रमपक्षतः, विश्वविद्यालयपक्षतश्च वाक्पुष्पाञ्जलिं पूर्वकं स्वागतं विनिवेदयामि। अद्यतन कार्यक्रमस्य मुख्यवक्तारूपेण विद्यमानाः सन्ति आचार्याः रामकृष्ण पेजाथे महाभागाः। ते तु चाणक्य विश्वविद्यालयतः एव आगतवन्तः सन्ति। एते शत अवधानिनः वर्तन्ते। शत अवधानि नाम पश्यन्तु, अवधानिनः भवन्ति परन्तु शत अवधानि नाम तत्र पार्थक्यं भिन्नं भवति। इति कारणात् एतेषां कृते अपि अहं मत्पक्षतः, विश्वविद्यालयपक्षतः, कार्यक्रमपक्षतश्च वाक्पुष्पाञ्जलिपूर्वकं स्वागतं सुस्वागतं च वितनोमि। तत्र इदानीम् एषः कार्यक्रमः वयं सर्वे अस्य कार्यक्रमद्वारा वयं सर्वे मुग्धाः, आप्यायिताः। अत्र कारणं किं भवति इति चेत् यत्र अवधानिनां वयं सर्वे नृत्यकलाविषये ज्ञानं प्राप्तवन्तः वा जानन्ति, सङ्गीतकलाविषये जानन्ति, चित्रकलाविषये एव जानन्ति, परन्तु अवधानकला नाम अत्र नूतनं किमपि वर्तते। अवधानकला किमिति मम चिन्तने भारतवर्षे एतावत् पर्यन्तं न जातम् एवं प्रकारेण कार्यक्रमः न जातः। एषः कार्यक्रमः प्रथमवारः अस्माकं विश्वविद्यालये भवति इति कारणात् भारतवर्षात् बहवः अवधानिनः अत्र पादं स्थापितवन्तः इति कारणात् वयं सर्वे धन्यधन्याः, कृतकृत्याः। अतः आदौ अत्रापि ये उपस्थिताः सन्ति अवधानिनः, तेषां कृते अपि प्रणामपूर्वकं स्वागतं विनिवेदयामि। तथैव अस्य कार्यक्रमस्य ये भवन्ति मणयः छात्राः, गले यदि माला नास्ति तर्हि शोभनं न भवति। तथैव सभाङ्गणे यदि छात्राः न सन्ति, अतः वक्तुं शक्यते आचार्यदेवो भवः, पितृदेवो भव, मातृदेवो भव, तथैव छात्रदेवो भवः इति अद्यापि नूतनम् आगच्छति। छात्रदेवो भव किमर्थं? छात्राः यदि न सन्ति तर्हि विद्यालय भवतु, महाविद्यालय भवतु, विश्वविद्यालय भवतु, शून्य एव भवति। तदर्थं छात्रदेवो भवः। अतः सर्वेषां छात्राणां कृते अपि मत्पक्षतः, विश्वविद्यालयपक्षतः तथा कार्यक्रमपक्षतः स्वागतं सुस्वागतं वितनोमि। तर्हि अद्यतन प्रसङ्गः अस्ति व्हाट मेक्स एन एक्जेम्पलरी अवधानम
ए फ्यू ऑब्जर्वेशंस अस्मिन् प्रसंगे अस्माकं निकटे अस्माकं मुख्य वक्तारः सन्ति डॉक्टर रामकृष्ण पेजाथे महाभागाः। एते अस्माकं विश्वविद्यालये एव ज्योतिषशास्त्रे विद्यावारिधिः एव कृतवन्तः। अतः ज्योतिषे एतेषां ज्ञानं तु अधिकं वर्तते। न केवलं ज्योतिषशास्त्रे, एतद् अतिरिच्य संस्कृतभाषासाहित्ये अपि इतिहासे अपि एते ज्ञानिनः भवन्ति, पंडिताः भवन्ति, महान्तः पंडिताः एव भवन्ति। अतः एतेषां कृते इदानीम् अहं निवेदयामि सर स्ववक्तव्येन स्व अवधानमेव कलाकौशलमेव प्रदर्शयन्तु इति। श्रीगुरुभ्यो नमः। कृष्णं वन्दे मन्थपाशधरं दिव्यार्भकाकृतिं शिखाबन्धत्रयोपेतं भैष्मी मध्वकरार्चितं। मञ्चम् अध्यासीनान् मम गुरुकल्पान् तत्र भवतः राधागोविन्दत्रिपाठिवर्यान् सप्रश्रयं प्रणिपत्य अन्ये च अत्र संयोजकाः विद्वांसः छात्राश्च ये उपस्थिताः सन्ति अधिगणकमाध्यमेनापि उपस्थिताः तान् सर्वान् अपि साधुवादैः प्रतोष्य मामकीने वाग्व्यापारे अहम् आत्मानं प्रवर्तयामि। प्रथमम् इदं निवेदयितुं कामोऽस्मि। नाहं शतावधानी, अहम् अष्टावधानानि निरूढवान् अस्मि। अतः तथापि भवद्वचनानि आशयरूपेण गृह्णामि। एतावदुक्त्वा अहं मम प्रस्तुतौ उपक्रमे सर्वेपि अत्रत्याः तन्नाम संस्कृत विश्वविद्यालयस्य अध्यापकाः छात्राश्च वर्तन्ते इति कृत्वा संस्कृतेनैव अहं प्रवर्तयिष्यामि। अत्र विषयः वर्तते वाट् मेक्स् एन् एक्सेम्प्लरी अवधानम्। आ फ्यू ऑब्जर्वेशन्स्। आदर्श इति शब्दः प्रयुज्यते अस्माभिः। वस्तुतः आदर्श इति शब्दस्य दर्पणः इत्यर्थः, परन्तु अधुना तावत् वयम् आदर्शशब्दं न जाने। अत्र तेलुगुदेशेपि आदर्श इति अनुकरणीयः इत्यर्थे प्रयुज्यते खलु, परन्तु वस्तुतः आदर्शशब्दस्य दर्पणः इत्यर्थः। अनुकरणीयः इति वक्तव्यं, तन्नाम यत् अस्माभिः अनुसर्तुं योग्यं भवतु। कश्चन किञ्चित् अनुकरणीयम् अवधानम् अथवा आदर्शम् अवधानं कथं भवेत्, कीदृक् भवेत् इति विषये तत्र केचन विषयाः अत्र प्रस्तोष्यन्ते। एते ये केपि विषयाः मया अत्र प्रस्तोष्यमाणाः वर्तन्ते ते तावत् तत्र भवतः शतावधानिनः रा गणेशवर्यस्य यः मम अवधानगुरुः तेन साकं सम्भाषं यानि चिन्तनानि प्राप्तानि, पुनश्च तदीयानि अवधानानि दर्शं च यानि चिन्तनानि प्राप्तानि, तदाधारेण एतान् विषयान् अहं प्रस्तुवन् अस्मि। तथा पठितुं योग्यं तत् पुस्तकम्, अपि च तेन साकमपि सम्भाष्य केचन अंशाः। एतत् न केवलम् एतदर्थं, किञ्च निरन्तरम् अवधानविषये यदा मम आसक्तिः समुत्पन्ना ततः प्रभृति एतानि चिन्तनानि प्रवर्तन्ते। अतः यान् अंशान् अहम् अत्र प्रस्तोष्यामि तत्र एतयोः कृते प्रथममहम् आधमर्ण्यं विनिवेदयन् अस्मि। अधुना वस्तुतः किमर्थम् अयं प्रस्तावः इति अस्माभिः प्रथमं चिन्तनीयं। यत् अवधानविषये मम चिन्तनमस्ति यत् संगोष्ठी नाम तत्र प्राप्तपरिचयाः एव आगच्छन्ति इति। संगोष्ठ्यः वस्तुतः अस्माकं चिन्तनानि परिष्कर्तुम् अथवा नूतनानि चिन्तनानि प्राप्तुं संगोष्ठ्यः आयोज्यन्ते, न तु प्राथमिकं परिचयं प्राप्तुं। तस्मात् हेतोः अहम् एवं चिन्तयामि यत् अत्र विशिष्य गतयोर्द्वयोर्दिवसयोरपि भूयस्यः चर्चा सम्पन्नाः, तत्रापि अवधानस्य परिचयस्तु प्राप्तः वर्तते इति अहं विश्वसिमि। इदानीम् आदर्शभूतम् अवधानम् अथवा अनुकरणार्हम् अवधानम् अथवा अस्माभिः यत् तन्नाम एतद् अवधानं नाम एवं भवेत् इति अस्माकं चिन्तनं यथा स्यात्, तादृशम् अवधानं कथं भवेत् अथवा तत्र लक्षणानि कानि इति चिन्तनं किमर्थं प्रस्तुतमिति अहम् आदौ प्रस्तोष्यामि।
वस्तुतः इदानीम् अयं कालः वर्तते यत् गतेषु कतिपयेषु वर्षेषु अवधानं सीमातीतं विधातुं महान्तः यत्नाः प्रवर्तमानाः सन्ति। वस्तुतः ततः प्राग् वयं पश्येम चेत् आन्ध्रदेशे पुनः कर्णाटकदेशे अवधानं परिचितम् आसीत्, परन्तु एतेषु वर्षेषु अपि च विभिन्नाः उद्यमाः क्रियमाणाः एव आसन्। कुटुम्बशास्त्रिणः यदा राष्ट्रीयसंस्थानस्य कुलपतयः आसन् तेपि विभिन्नेषु स्थानेषु आयोजयन्ति स्म। वरखेडिवर्याः इदानीम् आयोजयन्तः सन्ति, पुनश्च गोपबन्धुमिश्रवर्याः सोमनाथविश्वविद्यालये आयोजितवन्तः आसन्, पुनश्च कार्यशाला अपि सद्यः IKS डिविजन् इत्यनेन आयोजितः आसीत् 6 मासेभ्यः प्राक् NCERT तत्र देहल्याम्। एवञ्च उद्यमाः प्रवर्तमानाः सन्ति, अपि च अवधानं सर्वत्रापि प्रसृतं भवेदिति विषये उद्यमाः प्रवर्तमानाः सन्ति। तेन सहैव यदा वयम् अवधानविषये अस्माकम् आस्था भवेत्, अवधानस्य प्रयोजनानि अस्माभिः प्राप्तव्यानि इति धिया अस्माभिः अवधानविषये कार्यं क्रियते। एकम् अवधानप्रसारणपराणि कार्याणि आवश्यकानि। तत्र तत् समकालमेव अवधानस्य क्वालिटी, इदानीं वयं यद् अवधानं पश्यन्तः स्मः तत्र क्वालिटी विषयेपि अस्माकम् अवधानं भवेत्। अपि च वस्तुतः एतद्विषये अहं अत्र प्रागपि प्राक्तन एतस्मिन्नपि आसीत् यत् हम्बल् सब्मिशन् इत्यपि मया लिखितं वर्तते, यत् इदं नम्रं निवेदनं, यतः वस्तुतः इयं कला अत्यन्तं विशिष्टा। अस्याः कलायाः जनाः आकृष्टाः, यदा सकृत् अवलोकयन्ति एतां कलां जनाः आकृष्टाः भवन्ति, विभिन्नानि प्रयोजनान्यपि प्राप्नुवन्ति। इयं कला तादृशी विशिष्टा वर्तते। तर्हि कलायाः उत्कृष्टं स्वरूपं किम्, अस्याः कलायाः, न केवलम् अस्याः, सर्वासामपि कलानाम् उत्कृष्टं स्वरूपं किम् इत्यपि अस्माभिः ज्ञातव्यम्। अपि च यदहं कथयन्नस्मि एतत् साहित्य अवधानविषये एव वर्तते। अस्माभिः अवधानस्य विभिन्नाः प्रकाराः अपि दृष्टाः। साहित्यावधाने तत्र उत्कर्षः नाम कः, वयं केषु अंशेषु सत्सु इदम् उत्कृष्टम् अवधानम् इति वयं वक्तुं शक्नुमः इत्यंशे अस्माभिः चिन्तनं कर्तव्यं, येन इयं कला चिरं स्थास्यति। वस्तुतः कला तु स्थास्यत्येव, तत्र तु एतदस्ति एव, तत्र तु विश्वासः अस्ति एव, परन्तु अस्माभिः तदर्थं किं कर्तुं शक्यते इति अस्माभिश्चिन्त्यं। पुनश्च वाट् अबौट् द क्वालिटी आफ् अवधानास् इन् दीस् डेस्। सो अस्माभिः इदानीम् अवलोक्यमानानि अवधानानि यानि सन्ति तत्र क्वालिटी दृष्ट्या, तत्र गुणवत्ता दृष्ट्या अस्माकं चिन्तनमपि कर्तव्यं। वयं प्रायेण अवधानानि तत्र उत्कृष्टम् अवधानम् इति वक्तव्यं, एते शतावधानिनः सन्ति, सहस्रावधानिनः सन्ति इत्युक्त्वा वयं संख्यया वयम् उत्कर्षं पश्यन्तः स्मः। किं संख्यापि आवश्यकी, तत्र तु मम विप्रतिपत्तिर्नास्ति। किं संख्या मात्रं गुणवत्तां बोधयति उत अन्यत् किञ्चित् वर्तते तत्र। अवधानस्य निर्वहणस्य या गुणवत्ता वर्तते तदपि अस्माभिर्द्रष्टव्यम् इति मम जिज्ञासा। पुनश्च तद्विषये ह्यः मम सुहृदा साकं सम्भाषणावसरे शशिकिरणः इति यः उल्लिखितः, एवम् अस्माभिः एतदपि अवलोकितं यत् रामब्रह्मम् इत्याख्यः वस्तुतः आन्ध्रदेशे अत्यन्तं प्रसिद्धः संयोजकः, तेनापि कस्मिंश्चित् सन्दर्शने इदम् अभिप्रेतमासीत् यत् येषु दिवसेषु अवधानस्य गुणवत्ता क्षीयमाणा अस्ति इति। तन्नाम न केवलम् एतत् विभिन्नानाम् अवधानविषये ये सन्ति बद्धश्रद्धाः तेषामपि अयम् अभिप्रायः वर्तते। तर्हि केन हेतुना एते भवन्ति इति चेत्, प्रथमम् अवधानिनः पात्रं यद्वर्तते तत् तुल्यमेव पात्रं प्राश्निकानां वर्तते, सहृदयानामपि वर्तते। एतदस्माभिः प्रथमं मनसि कर्तव्यम्। अवधानं रसवत् तदा भवति यदा चालेञ्जस्, समाह्वाः यदा सम्यक् प्रस्तुताः भवन्ति। निषिद्धाक्षरी वा भवतु, समस्यापूरणं वा भवतु, दत्तपदी वा भवतु, अपि च प्रश्नाः तथा उत्तमाः भवेयुः। वस्तुतः एतदुच्यते खलु यत् सुवर्णस्य सुवर्णत्वम् अग्नावेव परीक्षितं भवति। यदि सुवर्णम् अग्नौ पतितुं यदि अग्निपतनात् बिभेति तर्हि सुवर्णस्य सुवर्णत्वं न प्रत्यायितं भवति। तद्वत् अवधानी यदि
तादृशेषु तादृशे प्रश्नप्रपञ्चे यदि पतितुं न सज्जः तर्हि अवधानिनः अवधानित्वं तु प्रश्नार्हमेव भवति, न तु एतद् भवति। तस्मात् हेतोः अपि च वीक् चैलेञ्जस् इति एकं, द्वितीयम् आर्गनैसिङ्ग् अवधान। इदानीम् अवधानानां संयोजनमपि तथा भवति, बहुत्र एतादृशी अपेक्षा भवति यत् वी वाण्ट् टु आर्गनैस् एन् अवधानं, सो केन् इट् बि डन् इन् 1 hour। सो ते 1 hour अथवा 1.5 hours ततोपि अधिकं समयं न यच्छन्ति। पुनश्च वदन्ति वयम् अवधानस्य अत्यन्तम् आसक्ताः, अवधानविषये अस्माकं महती श्रद्धा, वी वाण्ट् टु प्रमोट् अवधानम् इति सर्वं कथयन्ति, परन्तु तेषां समयः तावदेव भवति। अहं तन्नाम प्रयारिटीस् बहूनि भवन्ति, तत्सर्वं समीचीनं, परन्तु अहं तत् कष्टम् अवगच्छामि संयोजनस्य। परन्तु यदि अस्माकं तथा श्रद्धा वर्तते तर्हि तस्य वास्तविकं स्वरूपं यदस्ति तस्य अस्माभिः इदं न कर्तव्यम्। अतः तादृशान्यपि सन्ति। अपि च इदानीम् अस्माकं धन्यता अपि तथैव, एतत् हौ केन् वी टेक् इट् टु द नेक्स्ट् लेवल्, द नोशन् आफ् एक्सेम्प्लरी अवधानम् इस् वेरि एसेन्शियल्। तर्हि अस्माकम् आदर्शम् अवधानं कथं भवेत् इति अस्माभिः ज्ञातव्यं। पुनश्च तत् सम्बद्धं प्रश्नद्वयं, यत् यथा वयं पार्ट् टैम् टीचर्स् अथवा फुल् टैम् टीचर्स् इति वदामः, केवलं चिन्त्यतां यत् फुल् टैम् अवधानी इति कश्चित् अस्ति वा इति तदपि आवश्यकमस्ति। यथा शतावधानिनः गणेशवर्यः फुल् टैम् इत्यस्य कथनम् एतत्, तन्नाम सः तदपहाय तेन अन्यत् कार्यं नैव कर्तव्यमिति नार्थः, परन्तु प्रत्यहम् अवधानविषयकं चिन्तनं नाम तत् काव्यानाम् अध्ययनं वा भवितुमर्हति, प्रत्यहं कवनीयं। यदि वेदिकायां सः आशुतया यदि सः पद्यानि तत्र सृजेत् तर्हि गृहकाव्यमपि आवश्यकं, सः प्रत्यहं कवयेत्। महाकवीनां पद्यान्यपि तन्नाम उत्तमा कविता कीदृशी भवति इति तद्विषये अवलोकनान्यपि निरन्तरं कुर्यात्। तर्हि प्रत्यहं सः कञ्चित् कालम् अवधानसम्बद्धान् विषयान् चिन्तयितुं यदि समयं सः निवेशयति तर्हि सः फुल् टैम् अवधानी इति वक्तुं शक्यते। तादृशाः कति सन्ति इत्यपि अस्माभिर्द्रष्टव्यं। यथा शतावधानिनः गणेशवर्याः, ते प्रत्यहं दिनस्य कञ्चित् मुख्यं भागं ते तदर्थं निवेशयन्ति। अपि च अवधानविषये तेषाम् अध्ययनमपि अत्यन्तं निष्कृष्टं वर्तते। गर्किपाटि नरसिंहराववर्याणामपि तादृशं वयं द्रष्टुं शक्नुमः। तस्मात् तदपि अस्माकं द्रष्टव्यम्। अपि च तेन साकम् अन्योपि प्रश्नः भवति यत् यदि कश्चित् अस्तु अहं फुल् टैम् अवधानी बुभूषामि इति यदि अहं वदामि तर्हि मम वेतनम् आवश्यकं खलु, तन्नाम मासान्ते किञ्चित् धनम् आगच्छेत् खलु, तां व्यवस्थां कः पश्यति? इदानीम् अन्यत् यत्किञ्चित् अन्यं कलाप्रकारं यत् पश्यन्तु, यत् नृत्यं वा भवतु, सङ्गीतं वा भवतु, यद्यहं तां कलाम् अधीये कालानन्तरं मम द्वित्राः मार्गाः भवन्ति। यत् अहं विश्वविद्यालये कुत्रचित् अध्यापयितुं प्रभवेयं, नो चेत् अहं तां कलां पाठयन्नेव अहं मम वृत्तिं सम्पादयितुं शक्नुयाम्। परन्तु अवधानानि तत् अपि च प्रदर्शनानपि भूयांसि भवन्ति। यदि कश्चित् उत्तमः सङ्गीतज्ञः तर्हि बह्वीः वेदिकाः प्राप्नोति प्रदर्शयितुं, तेनापि तस्य किञ्चित् अर्थार्जनं भवति। परन्तु अवधानिनः, उत्तमस्यापि अवधानिनः वर्षे अवधानद्वयं वा अवधानत्रयं वा भवति। तत्रापि गौरवधनं कियत् भवति इति क्वचित् गौरवमेव धनं भवति, न ततोप्यधिकं। एतादृश्यः स्थितयः सन्ति। तर्हि यदि वयं ट्रूलि, इफ् यु आर् सेयिङ्ग् देट् we want to promote this avadhanam, we have to look into these aspects also. Otherwise, we cannot do anything. Api cha eta funding agencies api tathaiva bhavanti. If you are doing research on avadhanam, we will provide the fund. परन्तु अवधानी एव नास्ति, न भविष्यति चेत् किं वा रिसर्च् करिष्यते? अपि च अहम् एतत् न अहम् एतत् कुर्वन् अस्मि, परन्तु वाट् इस् द रियालिटी तद्विषये अहं वदन् अस्मि यत् अवधानविषये संशोधनार्थं वयं फण्ड् दद्मः, परन्तु अवधानिनः पोषणार्थं तु अस्माकं व्यवस्था न वर्तते इति। एते सर्वेपि अंशाः तत्र भवन्ति। एतेषु सर्वेष्वपि अंशेषु अस्माभिः मनः कर्तव्यं, मनः प्रवर्तनीयम् इति मम नम्रं निवेदनम्। अस्तु, इदानीं प्रथमम् अस्माभिः अवधानं नाम किम् इति ज्ञातव्यम्।
अवधानं काचित् कला वयम् अवधानम् एवं भवेत् तथा भवेत् इत्यादिकं वयं चिन्तयन्तः स्मः भवतु साहित्यावधानं नाम प्रथमम् अस्माभिः मनसि कर्तव्यम् अवधानं काचित् कला अपि च अस्मत् सम्प्रदायः अस्मत् ज्ञानपरम्परा कथयति कलायाः चरमं लक्ष्यं रसानन्दः तर्हि किञ्चित् अवधानम् अथवा काचित् कला यदि रसानन्दं न जनयति तर्हि सा कलाशब्दं नार्हति कलाशब्देन वाच्यं न भवति कं सुखं लाति इति कला यदि रसानन्दं न जनयति तर्हि एतन्नास्ति तर्हि रसानन्दः कथं भवति so art is incomplete without the rasaswada other outcomes of the avadhanam so avadhanasya rasananda matram na prayojanam अन्यान्यपि प्रयोजनानि सन्ति परन्तु रसानन्दः प्रमुखं प्रयोजनम् अन्यान्यपि प्रयोजनानि सन्ति यथा अवधानं यदाहं पश्यामि तदानीम् अहम् मानुषमनीषायाः एतावत् सामर्थ्यमस्ति इति अहम् अवगच्छामि अहम् अवधानं करोमि वा न वा तत्तु विषयान्तरं मानुषमनीषायाः एतावत् सामर्थ्यमस्ति इति अहम् अवगच्छामि यत्किञ्चित् भवतु तत् lateral thinking अथवा out of box thinking creative thinking अथवा यदा तु एतद् डिसिशन् मेकिङ्ग् इत्यादिकं यत् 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 कथ्यते अथवा यदा बह्व्यः समस्याः यदा पुरस्तात् भवन्ति तदा मया कथं सम्मुखीकर्तव्यम् एते सर्वेप्यंशाः अपि च पूर्वं कदाचित् कस्मिंश्चित् काले अधीतं किञ्चित् तत्र मां सहकरोति तत्र अवधानिनं सहकरोति तर्हि एतत् सर्वमपि अस्माकं बौद्धिकसामर्थ्यानि एतावन्ति सन्ति इति ज्ञातुम् अवधानं किञ्चित् उत्तमं कश्चित् उत्तमः माध्यमः द्रष्टा सर्वोऽपि ऐ एम् नाट् सेयिङ्ग् दट् हू एवर् सीस् द अवधानं दे बिकम् अवधानीस् बट I mean they may become they may realize their potential they may realize their cognitive abilities that can help them in their own ways okay so सः एकः अंशः द्वितीयः triggering the thirst for learning मया बहवः दृष्टाः विशिष्य कर्नाटके यत् ते गणेशवर्याणाम् अवधानानि विशिष्य यदा दृश्यन्ते तदानीं oh, I want to learn this. So in between, passingly, he discusses so many things. That is the key feature of the Avadhanams of Shatavadhani Raganesh. So he makes the versification and dharana without any effort. Because versification is like his day-to-day ritual. So therefore, in the Avadhana performance also, it doesn't make any difficult to versify for him. So that actually provides a lot of scope or space for so many other discussions. So he discusses about the culture, he discusses about the vast repository of the knowledge of India, and passingly he discusses other traditions also, Greek or European, all those things. So it actually triggers some kind of thirst in everyone that, oh, I must learn these aspects also. That also is one of the outcome of the Avadhanam. So all these things are the outcomes. So yada asmabhihi etani सम्यक् ज्ञातानि भवन्ति तर्हि पर्फार्मेन्स् कथं भवेत् इति ज्ञातुं शक्यते एवं खलु प्रथमं वयं एक्सामिनेशन् डिपार्ट्मेण्ट् अत्र ते कार्यं कृतमस्ति सो फस्ट् प्रथमम् अस्माभिः वाट् आर् द औट्कम्स् इति लिस्ट् क्रियते किमर्थम् औट्कम्स् तत् एतन्नास्ति तन्नाम काचित् श्राद्धक्रिया इव औट्कम्स् लेखनमिति नास्ति वस्तुतः तत्र औट्कम्स् अस्माभिः डिफैन् क्रियन्ते चेत् अस्माकम् एक्सिक्यूशन् कथं भवेत् इति अस्माभिः ज्ञातं भवति तदर्थम् अस्माभिः औट्कम्स् डिसैन् क्रियन्ते अतः पर्फार्मेन्स् मस्ट् बि अनलैस्ड् बेस्ड् आन् दीस् आस्पेक्ट्स् यदा किञ्चित् अवधानं यदा अहं पश्यामि तदनन्तरम् एतानि औट्कम्स् मया प्राप्तानि चेत् तदानीं ओ अहम् एकम् उत्तमम् अवधानं दृष्टवान् इति ज्ञातुं शक्यते इति निश्चेतुं शक्यते अदर्वैस् सो ऐ सॉ द अवधानम् आफ् दैट् ग्रेट् अवधानी दैट् मच ऐ होप् ऐ एम् मेकिङ्ग् सम् सेन्स् सो अस्तु अग्रे गच्छेम एण्ड् दिस् इस् द नीड् आफ् द अवर् अतः अहं प्रथममेव उक्तवान् अस्मि इट् इस् अ हम्बल् सब्मिशन् तस्मात् एतेषु अंशेषु अस्माकं अवधानं भवेत् इदानीं वाट् मेक्स् एन् एक्सेम्प्लरी अवधानं सो अवधानस्य लक्षणानि तन्नाम उत्तमस्य अवधानस्य लक्षणानि अस्माभिः एतेषु विभागेषु अस्माभिः
विभाजयितुं शक्यानि यत् तत्र की फीचर्स् कानि भवेयुः इति एकं कानि काम्पोनेण्ट्स् अवधानस्य अङ्गानि भवन्ति खलु अष्टावधानं विषयीकृत्य अहं वदन् अस्मि अष्टावधानस्य अङ्गानि कानि भवेयुः पुनः कीदृशानि भवेयुः अवधानिनः अप्रोच् इदानीं घण्टाद्वयम् अथवा घण्टात्रयं यदा अवधानि निर्वहति तर्हि तस्य अप्रोच् कथं भवेत् तत्र मुख्यं किं गौणं किम् अपि च अस्माकं सहृदयानां पुनश्च प्राश्निकानां रोल् किम् एतान् अंशान् आधृत्य अहं कथयन् अस्मि प्रथमम् एलिमेण्ट्स् पश्यामः यदि उत्तमं किञ्चित् अवधानं भवेत् तर्हि एते अंशाः अवधानि यदि सम्यक् निर्वहेत् तर्हि एते अंशाः आवश्यकाः प्रथमं चालेञ्जस् उत्तमानि भवेयुः यदि प्रश्नाः उत्तमाः न भवन्ति तर्हि अवधानं नीरसं भवति सहृदयानां आहा इति मूमेण्ट् एव न भवति प्रश्नाः इदानीं बहुत्र बहु वीक् क्वश्चन्स् अपि दृश्यन्ते तदर्थम् अहम् एतत् वदन् अस्मि अपि च स्विफ्ट्नेस् अहं बहु विचिन्त्य वदामि चेत् समयः अत्यन्तं प्रमुखः भवति यतः अवधानं तत् वस्तुतः एकाङ्गिन प्राश्निकाः वेदिकायां 9 जनाः दृश्यन्ते परन्तु अवधाने यदि म्यूट् भवति केवलं 20 सेकेण्ड्स् म्यूट् भवति तदानीं सभ्यानां किञ्चित् नैरस्यं भवति अतः तथा वेगेन वर्सिफिकेशन् तथा वेगेन पद्यरचना आवश्यकी न केवलं पद्यरचना वचनानि वा भवन्तु अथवा अन्यानि कथनानि वा भवन्तु यदि अहं मन्दं भाषे तर्हि अवधानं रसस्य परां काष्ठां नाञ्चति स्विफ्ट्नेस् आवश्यकम् इन्नोवेटिव् सोल्यूशन्स् कदाचित् परिहाराः समस्या कदाचित् अत्यन्तं सरला भवति अथवा प्रसिद्धा समस्या अपि भवति तर्हि परिहारे मया गणेशवर्याः दृष्टाः ते कदाचित् एवमपि वदन्ति एतादृशी समस्या मम पूर्वस्मिन् कस्मिंश्चित् अवधाने दत्ता आसीत् तत्र मया अयं परिहारः उक्तः आसीत् इदानीम् अन्यं परिहारं प्रददामि इति ते वदन्ति कदाचित् अपि च सर्वथापि अस्माभिः नावीन्यं प्रति अवधानी सर्वथा तथा उत्कः भवेत् नावीन्यविषये पुनः अतः इन्नोवेटिव् सोल्यूशन्स् पोएटिक् मेरिट्स् के श्लोकः पद्यम् अथवा श्लोकः काव्यम् इत्यनयोर्मध्ये महान् भेदः अस्ति काव्यं नाम तत्र वर्णनं भवेत् लोकोत्तरं किञ्चित् एतद् भवेत् यदि अहं नानाशास्त्रविशारदाः बुधवराः मीमांसापारङ्गताः अथवा सच्छास्त्रपारङ्गताः इति वदामि चेत् तत् एक्स्प्लनेशन् भवति डिस्क्रिप्शन् न भवति विवरणं भवति वर्णनं न भवति तर्हि वर्णनं नाम तत्र किञ्चित् काव्यमयं किञ्चित् भवेत् अतः पोएटिक् मेरिट्स् तत् आशुकाव्येपि साधयितुं शक्यते अतः पोएटिक् मेरिट्स् भवेत् ह्यूमर् हास्येन विना अवधानं न तिष्ठति तत्तु जानीमः एव सभारञ्जनम् अप्रोप्रियेट् इलाबरेशन्स् यथा मया उक्तं सतिप्रसङ्गे किञ्चित् तस्य विवरणं कर्तव्यं केवलं पूरणं धारणं भवति चेत् तत् नैरस्यं गच्छति सतिप्रसङ्गे विवरणं कर्तव्यं ते अतः अवधानं तादृशी कला वर्तते यत्र समकालं बोधः मोदः उभयं सेत्स्यति अतः अप्रोप्रियेट् इलाबरेशन्स् आवश्यकं सङ्गीतमपि आवश्यकम् एवञ्च एते अंशाः यत्र यदा सम्मिलिताः भवन्ति यथा कालिदासो ब्रवीति नाट्यं भिन्नरुचेर्जनस्य बहुधाप्येकं समाराधनं लोकः भिन्नरुचिः रुचयः भिन्नाः भवन्ति अतः यथा अस्माकम् एतत् अनलिमिटेड् अथवा फुल् मील्स् भवति भिन्नरुचिकाः भवन्ति जनाः परन्तु आगतः सर्वोऽपि स्वेष्टं किमपि स्वरुच्यनुगुणं किमपि प्राप्तवान् भवेत् अवधानमपि तथैव केचन सङ्गीतमिच्छन्ति केचित् हास्यमिच्छन्ति केचित् बोधम् इच्छन्ति अतः सर्वविधस्यापि जनस्य समाराधनं यथा स्यात् तथा अवधाने प्रवर्तेत तदपि मुख्यं भवति अपि च कदाचित् एतत् चालेञ्जिङ्ग् भवति एतानि सर्वाण्यपि अवधान्यधीनानि तन्नाम स्विफ्ट्नेस् वेगः अपि च काव्यगुणानाम् आधानं काव्यधर्माणाम् आधानम् एतत् सर्वमपि अवधान्यधीनं परन्तु चालेञ्जस् यदि प्राश्निकाः अत्यन्तं नीरसं प्रश्नं यदि कुर्वन्ति तर्हि अवधानी किं कुर्यात् तर्हि कदाचित् अवधानिनः इदमपि कर्तव्यं भवति इफ् द क्वश्चन् इस् नाट् चालेञ्जिङ्ग् देन् द पर्फार्मर् शुड् मेक् इट् चालेञ्जिङ्ग् तर्हि तेन इतोपि एकं किमपि कन्स्ट्रैन् स्वीकर्तव्यं यदि उदाहरण दत्तपद्यां सरलाः शब्दाः दत्ताः इति चिन्त्यताम् अस्तु मया इतोपि चालेञ्जिङ्ग् कर्तव्यं कथं कर्तव्यं किमपि कठिनं वृत्तं मया स्वीकर्तव्यम् अस्तु हरिणीवृत्तेन अहं कवयामि इति कर्तव्यम् अथवा अन्यदपि पुष्पिताग्र इति अर्धसमवृत्तानि भवन्ति
इतोपि कर्णाटान्ध्रयोः प्रसिद्धं चम्पकमाला उत्पलमाला इति वृत्तद्वयं वर्तते। तादृशं यदि वयं स्वीकुर्मः तर्हि यद्यपि एतद् भवति अहं तत् कठिनं कुर्वन् अस्मि तथापि भवति। इतोपि कर्तुं शक्यते। कदाचित् रामायणविषये रामायणस्य कश्चन प्रसङ्गः दत्तः, खर मारीच शूर्पणखा इति शब्दाः दीयन्ते इति चिन्त्यताम्। खर इत्यादिकाः शब्दाः रामायणे सम्यक् अनुयन्ति, सम्यक् युज्यन्ते। तर्हि मया किं कर्तव्यं? नखरन्ध्र इति मया एव कष्टम् आनेतव्यम्, आपादनीयम्। अस्तु, एतान् शब्दान् स्वप्रसिद्धे अर्थे नाहं प्रयुञ्जे इति निबन्धनं स्वयमेव अवधानी स्वीकृत्य सः प्रवर्तते चेत् तदानीं सभ्यानां रसः प्राप्तः भवति। कंस इति वर्तते, तर्हि अहं कथं वदेयं जनकं स इति किमपि करोमि चेत् कंस इति शब्दः आगतः भवति। अस्तु, एतादृशमपि अवधानी स्वयं स्वीकुर्यात्, नो चेत् रसः वस्तुतः प्राष्टिकानाम् इदं कर्तव्यं। यदि प्राष्टिकाः स्वकर्तव्ये प्रमत्ताः भवन्ति तर्हि अवधानिना तत् निर्वोढव्यं भवति। मेक् इट् चैलेंजिंग और कंपोज अ मोर चार्मिंग वर्स। नो चेत् प्रश्नः सरलः अस्ति तर्हि पद्यम् इतोपि सुन्दरतमम् अहं कर्तुं शक्नोमि किम्? उत्प्रेक्षा वा उपमा वा किमपि कृत्वा मया कर्तव्यं भवति। अस्तु, इदानीं किञ्चित् एतत् द्रक्ष्यामः। एकैकस्मिन् अंशे मया दर्शितं पर्प्लेक्सिंग चैलेंजेस, इनोवेटिव सॉल्यूशंस, पोएटिक मेरिट्स इति कतिपयानि उदाहरणानि पश्येम। प्रथमं चैलेंजेस कथं भवेयुः इति किञ्चित् उदाहरणं यथा अत्र दर्शितमस्ति। द आर्ट एंड साइंस ऑफ अवधानम् इन संस्कृत पुस्तकात् एतानि उदाहरणानि उपात्तानि। काचित् दत्तपदी दत्ता, रामस्य वर्णनं कर्तव्यं। पदानि तु रूप्तेरा, मस्ताना, प्यार मेरा, दीवाना इति 4 पदानि दत्तानि। पद्यं सर्वेपि जानीयुः। रूप्तेरा, मस्ताना, प्यार मेरा, दीवाना। अस्य परिहारः एवं कृतः अस्ति। नीलाभ्ररूपते राम समस्तानां शुभंकर, तत्तथा प्यार मे राम नदीवानंदवर्धन। वीक्षतां, नीलाभ्ररूपते राम, रूप इति कृतमस्ति, रूपते राम इति कृतं। मस्ताना संस्कृते तावत् कष्टं न भवति। समस्त इति शब्दं यदि वयं स्वीकुर्मः समस्तानाम् इति एतत्, परन्तु रूप्तेरा अपि च प्यार मेरा बहु दुष्यकं। दीवाना अपि कथञ्चित् आनेतुं शक्यते, तयोर्भयोः किञ्चित् दुष्यकं। तदपि तत्तथा प्यार मे राम, प्यार मेरा, तत्तथा प्यार मे राम, प्यार मेरा, नदीवानंदवर्धन। So in this way he employed the, I hope it is clear that the 4 words posed here are Rooptera, Mastana, Pyar Mera, Divana. So Dattapadi. So these words must be employed, and the Avadhani employed these words accordingly, and while the verse actually describes the Rama. So only one slight error we can see in this verse is Arame. So Ramu Kridayam is naturally Atmanepadi, but when it gets the prefix of A, Vyang Paribhyo Ramaha, rule says that it should be used as Parasmepadi. So I have to say Aramati, I can Aramami, I cannot say Arame, just like Viramami. So I have to say Aramami. If I say Aramami, then that Pyar Mera doesn't come. So Pyar Mera, it is not easy. So we can see that, and similar, so the questions must be posed in this way. I really liked the way it was, the question was phrased. And just to recall, when I was in Chinmaya University, so we had a Center for Indian Knowledge Systems, Center for Avadhanam. So we actually organized a competition of doing Samasya and Dattapadi. So in that one was like this only. Didi, Tera, Devar, Divana. These 4 words were given. Didi, Tera, Devar, Divana. So the topic was something I'm not able to recall. But that also is. So such questions actually make the event more engaging. Right? Atah tadanurodhenaiva asmabhi kartavyam. So let us see another samasya. Another challenge from the common component of samasya. So this is an example for Dattapadi. So what kind of
questions must be posed. So, for example, some other like Rama replying to Shurpanakha. So, the words given were Hame Tang Mat Karo. So, these words were given. Or describe the Manoratha. So, the words given were Baleno, Creta, Desire, and Baleno, Creta, Desire, and Tiago. So we have to, these are 4 modern day Rathas, right? But you have to describe Manoratha. Okay. And desire as it is you cannot bring, so you have to make it as desire or desire. So in that way you have to make. So these actually make the questions, the event also engaging. So it is the responsibility of a questioner. And you can see another such very elegant question, that the samasya was posed like Ramati Rama Varajo Rajo Mayorvyam. It is in Pushpitagra meter. So Ramati Rama Varajaha Rajoma Yorvyam. Rajomaya means dusty. So Rajoma Yorvi means a dusty surface. So Rama Varajaha Rajoma Yorvyam Ramati. So, and Rama Varaja, the younger brother of Rama, Lakshmi. So you have to take the moon, or isn't it? So what happens? The moon enjoys on a dusty surface. So this is the samasya, and the samasya has another element in that Ramati is used as a parasmaipadi. But Ramati is Atmanepadi dhatu. See, the challenge is twofold here. So one, the statement itself is inappropriate. So I have to come up with some novel idea to make it appropriate. The second thing, I have to correct the error also. Ramati. So my entire verse, when I frame the verse, so it should be errorless. So how Shatavadhani or Ganesh, it is his work. So how he composed the verse. So he made Brahmati. Ramati is there, no? So he added Bh before that. So it became Brahmati. So Brahmati is Parasmepadi. No problem. So Brahmati Ramavarajo Rajoma Yorvyam. So the first thing is Vyakarana doshaha parihritaha prathamam. Brahmati iti kritaha. तथापि तर्हि इदानीं चन्द्रः धूलीमये भूतले भ्रमति भ्रमणं करोति इति तस्यापि किमर्थमिति किमपि दर्शनीयं खलु. चन्द्रः भूमौ तु न परिभ्रमति. तर्हि कथं कृतं? तस्य कश्चन अत्युत्कृष्टः परिहारः कल्पनया आनीतः. पुरजिति विमुखी बभौ भवानी विरहरुजाथ शिवे तथा शयाने मुकुटमणिरसौ लुठन् विषण्णो भ्रमति रमा वरजो रजो मयोर्व्याम. कदाचित् भवानी पुरजिति विमुखी बभौ. So Ishwara and Parvati, they are the couple. So once, always actually husband and wife, sometimes actually they quarrel, right, between each other. So sometimes actually she was unhappy with Parvati was reluctant to unite with Shiva. So Shiva actually got the Viraha Vedana. So it's very poetic. So just like human beings actually, why those this is the freedom that we get in our parampara. Okay. So yada Parvati kupita vimukhi babhuva tada Shivaha Viraha Vedanaya trastaha Viraha Vedanayam kim kurvanti bhumau viluntanti. Bhumau te viluntanti tadanim Shivasya Shirasi Vidyamanaha Chandraha Rajoma Yorvyam Brahmati. So how novel, how innovative this idea was. Okay. So this kind of innovative, so these types of innovative solutions are actually, they bring essence to the Avadhana. Okay. And the meter also is not easy to tackle. And see, you don't have the option to, opportunity to just, no, now I have this idea cannot be fixed in this meter.
So earlier I composed the second pada in this way. So now let me rework on this. So you will not at all get the opportunity. So you have to frame all ideas, fit your ideas in the remaining three padas, and you will have to come up with the verse. So Ganesh ji is a master in doing that. So we can see such example with this. So always in our tradition, when we see the udaharana, immediately we have to see the pratyudaharana. Okay. So what kind of samasya or dattapadi become easy to tackle? So at some places they give Bharati atra santatihi. I can easily compose the verse. Or Chetas samutkanthate. I hope you recollect the entire verse. It is a popular verse. Reva rodhasi chetas vetasi tarutate chetas samutkanthate from Sheela Bhattarika. So that also, that last part is given as a samasya. So I have to come up with the novel idea. But it is easy to tackle. So dhanyatama avahami. People give such samasya, but it doesn't bring such aha moment to us. And in Dattapadi also, sometimes they give like raga, bhoga, tyaga, vega. It's easy to tackle. So, and all examples what I am giving here, I have seen several avadhanams, and from the avadhanams only, I am udaharana and pratyudaharana both have been collected from avadhanams only. Okay. And sometimes Aishwarya, Sridevi, Madhuri, Manisha, so Bhagavad Bhakti Varnaniya. You may find once it's interesting that, oh, all Bollywood heroines have been given. But they are all Sanskrit words. It is not difficult to employ these words in a Sanskrit verse. Okay. Whereas if you give the words like Malaika, then it becomes difficult. Mallika is there, but Malaika is not there in Sanskrit. So I have to make in a way like Sunirmalaika, Sunirmala Eka, Sunirmalaika. So in that way I have to make. Okay, but these are proper Sanskrit words, and there is no difficulty in employing these words in a verse. Okay, so what the conclusion here is, it is the duty of a questioner, the Pritchaka, to pose such challenges, and it is not to defeat the Avadhani. Okay, there is another notion, perception of the people is, it is a competition, and Pritchaka should defeat the Avadhani, or Avadhani should defeat the Pritchakas. Yes, it is a kind of competition where yatra asyam spardhayam Pritchakaha Avadhani cha parasparam spardhante, parantu there is no space for defeating or beating. Okay. Antato gatva ubhavapi vijayino bhavataha. Pritchakaganaha Avadhani cha ubhayorapi vijayaha. Yatha kavya lakshanam kuntaka braviti khalu yat shabdarthayoh parasparam spardha bhavet. Antato gatva vijayah kasya kavyasya vijayah. Tatra shabdah artham parajayate atho arthah shabdam parajayate iti nasti. Ubhayorapi utkarshena kavyam utkrishtam bhavati. Tadvat avadhaninaha pritchakanancha spardhaya avadhanam utkristam bhavati. Atah tadapi asmakam manasi bhavet. No chet, actually many people have this misunderstanding. Yada avadhani, no, I am not able to tackle this iti yada vadati, tadanim pritchakanam vijayotsayopi kvachit drishtaha. Etat tatha nasti. Purvam rajasabhasu tatha bhavati sma, bhavatu nama, tatra tu spardhanam karanamapi bhinnam bhavati sma, parantu idanin tavat vayam asmakam manasi etadu spardha kalacha. Ubhayoh sangamaha vartate avadhanamiti asmabhi मनसि कर्तव्यम्. इदानीम् अन्यान्यपि उदाहरणानि अत्र इन्नोवेटिव् सोल्यूशन्स् इति इदमपि अत्र वीक्षतां, समस्या वीक्षताम्. अक्षबलं शकुनिमाजुहाव जनकजा इति समस्या. अक्षबलं शकुनिमाजुहाव जनकजा. जनकजा नाम सीता. सा शकुनिम् आजुहाव, शकुनिम् आहूतवती. So Sita calls Shakuni. Sita was in Treta Yuga and Shakuni was in Dwapara Yuga. And Shakuni is Akshabala. So he is good in dice game. And another question, and it actually gives some other meaning also. Ahwana, calling. It gives some other meaning also. So how Avadhani tackled is, he made Haryakshabalam. हर्यक्ष शब्दस्य लयन इत्यर्थः. हर्यक्षबलं शकुनि माजुहाव जनकजा इति कृतवान्.
So this is called as Shabdachala. So I am taking the Shabda by adding something prior to it. I am converting the Shabda into another way. And then Haryakshabala means the one who has the power of a lion. Okay, so Haryakshabalam Shakunim, again Shakuni is there. But another meaning of Shakuni, of the term Shakuni, is bird. So Shakuni is a popular character of Mahabharata, and another meaning for the term Shakuni is bird. So Janakaja, Sita called the bird who is mighty. Yatha simha balam, simhasya yuva balam yasya, tadrisham pakshinam ajuhava ityarthaha bhavati. Who is that bird? It was Jatayu. Okay, so Rakshodhamena mushita vakshastadana purassaram sashumukhi raksharthamatmano hari yakshabalam shakunimat juhava janakaja. Itopi atra vikshatam, how the verse was beautified. So ksha in Sanskrit, this adiprasa is not compulsory. In Kannada or Telugu languages, adiprasa, the second word, second letter should be same in all four padas. But in Sanskrit it is not mandatory, but the poet actually employed ksha in all padas as a second letter. So we can see Rakshodhamena mushita, Vakshastadana, Raksharthamatmano, Akshabalam. So it adds beauty. It's not only solving the problem, but adding the beauty also, so that the connoisseurs actually get more joy. So, and another samasya, pahi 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 mam is a samasya. It's very simple. Okay, pahi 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 mam. It's very simple. But why the same word is getting repeated 7 times? Okay, I can say that he was in he was greatly distressed, and he is saying, "Ayo, kapadu, kapadu." We repeatedly say, no, in that way you can say, but the verse actually says, "Loka sapta kaprasarpina swarena sattvaram." So this is the episode of Gajendra Moksha. So when that elephant loudly called upon Srihari, so it reflected in 7 lokas. So the same word got reflected in 7 lokas. So pahi got it got echoed 7 times. See how beautifully he brings some poetic reason for employing the word 7 times, pahi. So those things also sometimes those things also do matter. Let us go to another. So poetic merits. Bahunam yam dharana asti yat ashu kavita तन्नाम सभायां यदा पद्यं रच्यते अथवा आशु रूपेण पद्यं यदा रच्यते तदानीं तत्र काव्यधर्माणाम् आधानं दुश्शकम्. Many people have this opinion. It's very difficult. It is impossible to add the flavor in the verses, particularly when we compose sabha kavya. But and many avadhanis also think so, that in avadhana it is if you are composing verses or composing a poetry at your own time, at your own space, then it is possible. In avadhana it is impossible. So many people have such perceptions. But if we see that Mahabharata was itself an ashukavya. So Mahabharata says Tribhir Varshai Sadotthaya. So Vyasa took 3 years to compose the Mahabharata. 3 years means roughly 1000 days. So Mahabharata contains 1 lakh verses. 1 lakh divided by 1000. So 100 we get. So the strike rate of Vedavyasa was 100 verses per day. And Vedavyasa, it is not that he took Mahabharata as a project and he left all his other duties. He sat with Mahabharata. It was not like that. He used to employ some part of his time for composing Mahabharata, not entire time per day. So roughly he might have taken 1 hour or 2 hours per day to compose the Mahabharata. And it is Ashukavya. And if you see that dhara is required to compose a poem or to write a novel, that dhara is required. You cannot say that I will compose 1 verse per day.
It doesn't go like that. When some idea comes, it goes on like a flow. So Mahabharata and Paduka Sahasra, a popular one, that 1000 verses composed in one night. And Rukminisha Vijaya of Vadiraja Yatishwara, 19 cantos composed in 20 days. So it's possible. I mean, Ashuka bringing those poetic merits in verses also is possible. And we can see some examples. Since the time doesn't permit, I am actually going little faster. And this is another very interesting akrot, pista, kharjur, badam. 4 dry fruits were given, and the question was Strinam atho yuvatinam prishtataha dhavatam purushanam avastha varnaniya. Very appropriate for the students. Okay. तत्र त्रिषु पादेषु त्रयः दृष्टान्ताः प्रदत्ताः. तदपि मुख्यं. दृष्टान्तः अलङ्कारः खलु. अहल्यार्थं शक्रोटति मुनिवने शापविवशः. अहल्यार्थं शक्रः अटति. सो अहल्यायाः पृष्ठतः शक्रः इन्द्रः गतः, सः शापग्रस्तः बभूव. कपिस्तावन् मित्रं भवति परमं रामनृपतेः. रामः सीतार्थं कपिना साकं मैत्रीं. हनुमान् तथापि कपिः इति स्वीक्रियते. कपिना साकं मैत्रीमाप. निजास्यं खर्जूरोदर इह जहात्युक्तिरतये. सो सरस्वतीं कामयमानः ब्रह्मा शीर्षमेव एवं तस्मात् निरालम्बा दामच्युतपशुसमा हन्तपुरुषाः इति तत्र बादाम् इत्यादिकाः शब्दाः अपि सम्यक् योजिताः तदपि. And you can see that no waste word is there in these verses. So sometimes merely we are very fond of using chaveituhi. And some vyartha visheshanas also, but in these verses we can see such things. And poetic merits, there are a wide range of topics also. Homer was given as a topic to compose a poem, so how it was done, and rain, and Ashoka tree, modern dance. देवानामिदमामनन्ति इति पद्यमस्ति खलु, तस्य एतत् पद्यरूपेण दैत्यानामिदमामनन्ति युवकाः कान्तासवं चाक्षुषम् इति नाट्यं भिन्नरुचेर्जनस्य इत्यस्ति खलु, तस्य एतत् कृत्वा डिस्कोस् कन्नरुचेर्जनस्य बहुधाप्येकं विपाकास्पदम् इत्यपि कृतमस्ति. भवतु एतत् चाटुरूपेण कृतमस्ति. ओके, सो द नेक्स्ट् थिङ्ग् इस् काम्पोनेण्ट्स्. यदा वयं पश्येम अवधाने निषिद्धाक्षरी समस्यापूरणं दत्तपदी अप्रस्तुतप्रसङ्गः आशुकविता काव्यवाचन. आन्ध्रावधाने वर्णनम् इत्युच्यते खलु, कर्णाटके तावत् आशुकविता इति शब्दः प्रयुज्यते. भेदः अयमस्ति यत् वर्णनम् इति यदुच्यते तत्र चतुर्षु पद्येषु एकं पद्यं, चतुर्षु चक्रेषु एकं पद्यं सम्पन्नं क्रियते, परन्तु आशुकविता इत्यत्र चतुर्षु चक्रेषु 4 पृथक् पद्यान्येव कर्तव्यानि. सो चैलेंज इस् मोर्. अपि च काव्यवाचनमित्यपि तथैव. कश्चित् कस्माच्चन काव्यात् सुश्राव्यं किञ्चित् पद्यं गायति, तत् कुत्र वर्तते, तस्य स्वारस्यं किं, सर्वम् अवधानिना विवरणीयं. तदपि महदध्ययनम् अपेक्षते. So these components are essentials. So these 5, because as I mentioned earlier, as we discussed earlier, that what are the outcomes of avadhanam. So these things like provide space for mixture of constrained poetry. Chitrakavyam nama constrained poetry. So किञ्चित् निबन्धनं भवति. तद् अनुरुन्धानः अवधानी तत्र पद्यं रचयेत्. सो कंस्ट्रेंट पोएट्री, पोएटिक ब्यूटी, इलाबरेशन्स, ह्यूमर एंड म्यूजिक, एतेषां कृते स्पेस प्राप्तं भवति एतेषु 5 स्वङ्गेषु. सो इन अदर 3 components we can do it the way we can do it more innovatively or more appealing to the audience, according to the audience or according to the desha kala, we can make some adjustments. So in those there is still scope for some new ideas also. So for example, Sankhya Bandha, which is not popular in Andhra Pradesh. So in Karnataka very popular, that 5x5 magic square. So in place of Ghanta Ganana, that was introduced. So in that way, and Ghanta Ganana also is a challenging one. What I am saying that there is a space for some innovations. So every day we can come up with some new ideas. Okay. So there are some other things also, like new editions. Ashu Anuvada, Ganesh sir employed it. And Antyakshari also brought in as a
part of Ashtavadhana. So, Shankar, who is another poet and gifted poet and Avadhani, he brought Ashu Antyakshari. Antyakshari also must be done not from the popular poems, Ashu. So, such things also can be done. And some other things like what is the appropriate meter for Nishiddhakshari. Those things also we must see. That many times people go with Anushtup. But you can go till Vasanta Tilaka. That up to 14 syllables per pada is doable. Okay, and particularly Rathodhata or Druta Vilambita, Upajati are more suitable for this component. So these things also, it requires time. And approach of the Avadhani, less time for Purana and Dharana. So what, if you see the Avadhanams of the Dr. R. Ganesh, he provides more space for Sahitya Samvada, elaborations on different aspects. So how it becomes possible? When I do Purana and Dharana swiftly, I mean, if I don't take much time for Purana and Dharana, if I take more time for filling Nishiddhakshari or Samasya Purana and all, my entire time will be going with the same. I cannot get much time. So I have to get much time, then versification requires a lot of speed. And for that, Griha Kavitva, every day an Avadhani must compose 1 or 2 verses minimum. So that actually brings that swiftness on stage. So more time for Sahitya Samvada. So this should be the approach. And every minute of the audience, so we say, no, paisa vasool. So everyone actually should experience that 3 hours full paisa vasool. So in that way, it is the duty of Avadhani to make all these things possible, and it is not impossible that we see such Avadhanams. So this is what I wanted to say, that an exemplary Avadhanam should, an ideal Avadhanam should have these characteristics. So that is the idea, and it's our duty to take the art form to the next level. Okay, so, and when I say our, the Avadhani, the connoisseurs, the organizers, the Prashnikas, it's everyone's duty. Let us try our best to, vastutah, iyam parampara asmakam krite एतादृशं कला विशेषं प्रदत्तवती अस्ति, अन्यत्र कुत्रापि एतादृशं प्राप्तुं न शक्नुमः। अस्माकमिदं कर्तव्यं यत् उत्कर्षः, कलायाः उत्कर्षः अपि प्रापणीयः, कलायाः प्रसारोऽपि भवेत्, तदर्थं बहुविधाः उद्यमाः क्रियमाणाः सन्ति। तत् स्तुत्यर्हं, विशिष्य सम्पदानन्दमिश्रवर्याः एतत् प्राजेक्ट् अपि स्वीकृत्य बहुत्र कलां प्रसारयितुं, पुनश्च अस्याः कलायाः प्रयोजनेष्वपि वैविध्यं प्राप्तुं यतमानाः सन्ति। परन्तु कलायाः उत्कर्षः, यथा मया उक्तं, कलायाः सर्वाणि प्रयोजनानि तदैव प्राप्तुं शक्यानि यदा कला उत्कर्षं प्राप्नुयात्। अतः अस्माभिः तदर्थं यत्नः कर्तव्यः इत्युक्त्वा किञ्चित् अधिकसमयः स्वीकृतः स्यात्, तदर्थं क्षमां याचमानः अहं सर्वेभ्यः अपि, विशिष्य सावधानं श्रुतवद्भ्यः भवद्भ्यः सर्वेभ्योऽपि अहं प्रणामान् विनिवेद्य, इफ देयर आर एनी क्वेश्चन्स आई कैन टेक अ couple 2 or 3 if time permits also, if with the permission of chair, otherwise okay. If no question, then once again नमस्कार महोदय, मम नाम भरत शर्मा। एतत् चैलेंजिंग क्वेश्चन्स् इति भवन्तः उक्तवन्तः प्राक्। अस्मिन् अवधाने किन्तु एतत् चैलेंजिंग क्वेश्चन्स् प्रक्रियायां पृच्छकाः एवं दास्यन्ति दुष्करप्रासनियमरूपेण। इत्युक्ते मत्स्य शब्दं पादादौ ते यच्छन्ति, ते दास्यन्ति, अथवा मूर्ख शब्दं दास्यन्ति। यत्किमपि
किन्तु तेषां पार्श्वे पूरणं न भवति। केवलम् अवधाने सामर्थ्यपरीक्षणार्थमेव अवधानिनः सामर्थ्यपरीक्षणार्थमेव सभासु तत् दुष्करप्रासपद्धतिं एवमेवं तां दुष्करप्रासपद्धतिं ते प्रदर्शयन्ति इति अपि द्रष्टव्यः अंशः एव इति मम एवं समीचीनं स्थाने स्मारितं भवतः। सो यदा प्रश्नः क्रियते प्राश्निकस्य समीपे तस्य उत्तरं भवेत्, तदपि समुचितम् उत्तरं भवेत्। So it is very essential. So many times I also experience the same this one. So they give simply like Mercedes योजयतु इति संस्कृतपद्ये योजनमेव केवलं मया एकम् उदाहरणं दत्तं, तथा अर्जेण्टीना इति तादृशां शब्दान् दत्त्वा योजयतु इति उच्यते चेत् यत् सर्वात्मना अशक्यं किं दुश्शकं वा इति अस्माकं तत्र इदं भवेत्। विशिष्य दत्तपद्याम् एतादृशं बहु भवति। अपि च यत्र प्रासः नियतः तेलुगु कर्णाटावधानेपि तथा अस्ति। उदाहरणार्थं तेलुगुपद्यमेव इति मन्ये प्रायः स्ट्रा इति प्रासः दत्तः शार्दूलपद्यं तदा अवधानि अपि ईष्ट्रा प्रास इत्येव आरब्धवान् आसीत्। तत्र एकं स्ट्रा इति प्रथमपादे आनेतव्यं खलु, ईष्ट्रा प्रास इत्येव सः पद्यं कृतवान् आसीत्। एतादृशं बहु दुष्करम्। अपि च कर्णाटावधाने अपि गणेशवर्याणां कृते एतत् दत्तमासीत्, विस्की हीरे शतावधानि नुडिवं नूरारु पद्यङ्गळम्। When Avadhani takes whiskey, he can compose more than 100 verses. So the challenge is, one, you have to give the solution. The second one, ski should come in every pada. And very interestingly, Shatavadhani Ganesh did that riske takkele. So whiskey is an English word, no? So he employed 4 English words only in that place, risk, and so such words he used. So, but it is difficult, and the questioner should have the answer for that. So that, I mean, once again, and even in Kavya Vachana, so what happens, many poetry are either unpublished are there, and very rarely known poems are also there. If you recite one verse from completely unknown poem, some one verse from Sadukti Karanamrita, who can recognize it? So then there are some kind of things, but it should not be like prefixed. But the questioner should understand the nature of the avadhanam. True, that is the. I thank you for bringing that question. Dhanyavadah. And once again, I want to say that the exemplary, or the idea of the notion of exemplary avadhanam is, as of now, it is very difficult. And as I mentioned earlier, pratha adav maya idam uktam asit. Yet there are funds available for doing research on avadhanam, but no fund is available for the survival of avadhanam. For survival of avadhani, not avadhanam. So where actually avadhanam actually resides? In avadhani. So, but no one, if I say that I will stay by just performing avadhanam, don't ask me to prepare the curriculum, don't ask me to do other things. I mean, becoming avadhani means it requires a lot of reading, a lot of studying and other. So I will be happy by doing that, but there is no organization to provide the funds. And UGC one of the purposes of this Avadhana Sangam is that, and tomorrow we have a session, panel discussion on this, like how do we support for the survival of Avadhanam and Avadhani especially. So I saw that, and I saw that you are also the panelist. Yes. So just brought it to your attention also. Thought of bringing it to. With regard to what he pointed out, no, this Bharat Sharma. You all know about Vasishtha Kavyakantha Ganapati Muni, who is one of the greatest Avadhanis, you can say, of this age. So he was challenged by many tough level Pruchakas, very tough questions. So in one of the Avadhanam, the Vestakshara Kathanam, usually Vestakshara Kathanam has to be short, like
maybe padadvayam of Anushtup maximum. Even full Anushtup also will become difficult for the Avadhani. And in one of the Vestakshara Kathanam, in one of the Avadhanam, he was asked by the Pruchhaka, given a verse is in Sragdhara, full, 21 syllables. And there he used Anuprasa, Psa so many times, Ksha so many times. I'll read out the verse which was given to him in Vestakshara Kathanam. Apsam, Drapsam, Alipsam, Chirataram Acharam, Kshiram Adraksham Draksham Sakshad Ajaksham Madhurasa Madhayam Dragavindam Marandam Mocha Macha Mamanyo Madhurima Garima Shankaracharya Vacham Achanto Hantakim Tairalamapicha Sudhasara Sisara Simana. This was the Vestakshara Kathanam. So how does one Avadhani address to it in Vestakshara Kathanam? And there you have to rearrange the whole thing because it's given to the Avadhani in a disorderly manner. Then Avadhani has to rearrange, remember, and then reproduce it at the end. And what did Ganapati Muni do? He had such a sharp memory. He not only reproduced it, he reproduced it from end to beginning. He reproduced it end to beginning, and at the end, like Avadhani has to comment on a famous verse. So he took this particular verse and showed 14 poetic blemishes in this particular verse. Kavya dosha. So 14 kavya doshas he showed in this. This is on record. So this is the kind of Avadhani and the quality of Avadhanam which was there. And one more thing, because the Avadhani is forced to compose spontaneously on the spot, it's very difficult to maintain the poetic quality. So that's why most of the Avadhana shlokas, they may not have, anyway the Chitrakavya is considered as Adhama Kavya. But the acumen, the mind which is necessary, the intelligence which is needed, the poetic ability which is necessary for composing Avadhana or to become an Avadhani is evident by looking at the productions of many Avadhanis, the poetic compositions of many Avadhanis. Those are spot compositions, Ashu compositions. That's why Dhara. And one more thing I wanted to say, I remembered when he was giving so many examples. So when we organized the first Avadhanam in Pondicherry, there it was kind of first Avadhanam, where I also experienced the Avadhanam for the first time. Dorbal Prabhakar Sharma was the Avadhani. And that time the Vice Chancellor of this university, I don't remember his name, it was in 2000, year 2000. So he was the Adhyaksha. So he gave a beautiful example of one of the Avadhanam. Kunda kunja mamum pasya sarasi ruhalochane. This is what is Radha, Sakhi is asking Radha. And Radha is saying, Amuna kunda kunjena kingna Sakhi prayojanam. Atra arthadvayam vartate. So Sakhi is asking Radha, Sakhi Radham pruchati, Kunda kunja mamum pasya sarasi ruhalochane. O kamalalochane, padmalochane, padmanetre radhike, amam kunda kunjam pasya. Radhayaha uttaram kim asti, amuna kunda kunjena kingna sakhi prayojanam. So what is the use of this kunda kunja? Parantu tatra iti shleshah asti evam prakarena. Radha vadati amuna kunda kunjena mukar rahitena amu mukar rahitena kunda kunjena kim nah prayojanam asmakam prayojanam tu mukunda sahitena kunda kunjena नंद अमुना कुंद कुंजेन एवं प्रकारेण अवधानेन बहु अद्भुतं श्लोकं रचयन्ति अवधान समये इति अवधानस्य वैशिष्ट्यं धन्यवादः अन्यं कञ्चित् अंशम् उक्त्वा अहम् उपसंहरामि यत् आदर्शम् अवधानम् इत्यस्य अभिप्रायः एवमस्ति यत् गोल् अस्माकं तथा भवेदिति परन्तु एव्री अवधानं मे नाट् बी एबल् टु रीच् देट् गोल् बट् अस्माकं प्रयत्नः तदर्थं भवेदिति कदाचित् तस्मिन् दिवसे कीदृशी ग्रहगतिर्भवति तदनुरोधेन अवधानस्य परिसमाप्तिर्भवति परन्तु अस्माभिः एतन्न चिन्तनीयं यत् अवधानं नाम एतावदेव इति न चिन्तनीयं तदर्थं निरन्तरं यत्नः अनुवर्तेत इत्येव कथनस्य ओवराल् आशयः
अस्तु, धन्यवादाः पुनरपि। साहित्य अवधानं वयं सर्वे इदानीं श्रुतवन्तः। साहित्यिकाः तो रसिकाः भवन्ति। मैं तो एक चॉकलेट मांगा था, लेकिन सार ने पूरा मिठाई का डब्बा दे दिए, तो इसलिए योगिनः तो ये अवधानिनः भवन्ति ते योगिनः भवन्ति इति मम मतमस्ति। किमर्थम् इति चेत् चित्तवृत्तिनिरोधः योगः पतञ्जलिना उक्तं। चित्तवृत्ति तो भवति, किमर्थं स्वरूपदर्शनार्थं, स्वस्वरूपदर्शनार्थं चित्तवृत्तिनिरोधः भवन्ति, परन्तु अवधानिनां चित्तवृत्ति स्वस्वरूपदर्शनेन सह अवधानकलामपि प्रदर्शयितुं तेषां योग्यता अपि भवति। तदर्थं ये अवधानिनः भवन्ति ते योगिनः भवन्ति। योगिनां समागमे अस्माकं विश्वविद्यालयः धन्यः, अस्माकं छात्राः धन्याः, अस्माकम् अध्यापकाः अपि धन्याः, कर्मचारिणः अपि धन्यधन्याः इति उक्त्वा इति अवधानिनां कृते प्रणामाञ्जलिं निवेदयामि। अत्र पश्यन्तु, हिन्दी गीतम् अस्ति। अस्माकं संस्कृतसाहित्ये ये श्लोकाः सन्ति तत्रापि हिन्दी गीतानि एव वर्तन्ते। कथम् इति एकम् उदाहरणं, दीदी तेरा देवर दीवाना, ओ दीदी तेरा देवर दीवाना, हाय राम कुड़ियों को डाले दाना। इदं गीतमेव तत्रैव श्लोके एव आसीत्, ते प्रदर्शितवन्तः। एवं प्रकारेण रूप तेरा मस्ताना, प्यार तेरा प्यार मेरा दीवाना, तत्रापि नाम वयं न जानीमः। प्रतिदिनं श्लोकादयः पठित्वा एव कण्ठस्थीकुर्मः, परन्तु तत्रैव यदि वयम् इतस्ततः कुर्मः तत्रापि हिन्दीगीतम् आगमिष्यति इति इदानीम् अस्माकं ज्ञानं जातम्। इति कारणात् अद्यतन ये मुख्यवक्तारः भवन्ति तेषां कृते अहं धन्यवादपूर्वकं प्रणामाञ्जलिं विनिवेदयामि, कृतज्ञतां च समर्पयामि। अस्माकं निकटे अद्यतन कार्यक्रमस्य अध्यक्षाः भवन्ति आचार्याः राधागोविन्दत्रिपाठीमहाभागाः। तान् अनुरुन्धे आगत्य अस्मान् उद्बोधयन्तु इति। स्फुरत्सहस्रारशिखाति तीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्रणवनाशी विष्णुः चक्रं सदाहं शरणं प्रपद्ये। श्री गुरुभ्यो नमः। अवधान संगम अवधान संगम इति कार्यक्रमे तृतीय दिने प्रथम सत्रे समवेताः ऋषिहुड् विश्वविद्यालयात् समागताः सन्ति। ज्येष्ठ भ्रातृकल्पाः आचार्यः संपदानंद मिश्र महोदयाः, तथा राष्ट्रस्य विविध प्रान्तेभ्यः समागताः सन्ति अवधानिनः, विद्वांसः, तथा अस्मिन् सत्रे विशेषरूपेण अवधानकलायाः वैशिष्ट्यं प्रतिपादयितुं समागताः। विषयं तावत् उपस्थापितवन्तः आचार्याः रामकृष्णमहोदयाः, अत्यन्तं परिचिताः। अपि च उपस्थिताः अवधानिनः एवं कार्यक्रमस्य अस्य समायोजकाः प्रोफेसर सच्चिदानन्दमूर्तिवर्याः, डॉक्टर एस वैष्णवी महोदयाः, डॉक्टर कुमार महोदयाः एवं छात्राः छात्राश्च। अवधान संगमः एतादृशं कार्यक्रमं
आयोजयितुं यत् चिन्तनं प्रसृतं तद् वस्तुतः अत्यद्भुतं चिन्तनं। किमर्थम् एतादृशं चिन्तनम् आरब्धम् इत्युक्ते यदि वा अवधानकला सम्बद्धकार्यक्रमाः आयोज्यन्ते, परन्तु साम्प्रतं शिक्षानीतौ 2020 इत्यत्र भारतीयज्ञानपरम्परायाः संवर्धनं संरक्षणं करणीयम् इति या च मनीषा वर्तते भारतसर्वकारस्य, तद्दृष्ट्या भारतीयज्ञानपरम्परायाः संरक्षणाय संवर्धनाय भारतसर्वकारपक्षतः इदम् एकं प्रोत्साहनं यत् रामकृष्णमहोदयैः उक्तम्, अवधानकलायाम् अनुसन्धानं कर्तुं प्रोत्साहनम् अस्ति, अभिप्रेरणम् अस्ति, परन्तु अवधानिनां कथं तावत् उदरपोषणं भवति तस्मिन् विषये चिन्तनम् एतावत्पर्यन्तं नैव कृतमस्ति। भवद्भिः स च प्रस्तावः उपस्थापितः एवं तदनु स च विषयः अपि अग्रे चर्च्यते पैनल डिस्कशन् सन्दर्भे। अत्र तु समयः अल्पः वर्तते। एकं च विषयं केवलम् अहम् उक्त्वा विरमामि। आसक्तिः, अवधानकला तदानीमेव समृद्धा भवति यदा अवधानिनः आसक्तिः भवति। यदि वा देर् आर् मेनी फैक्टर्स, स्मृतिः, नॉलेज, इंटेलिजेंस, अटेंशन इत्यादि बहूनां समागमः स्यात्, तथापि आसक्तिः स्यात्। यदि अवधानकलां प्रति आसक्तिः वर्तते तर्हि सुतरां तया आसक्त्या आत्मशक्तिः संवर्धिता भवति। अत्र कदाचित् आसक्तिः विषये आसक्तिः कदाचित् आत्मशक्तिं न वर्धयति। विषयेषु भौतिकेषु आसक्तिः आत्मशक्तिं न वर्धयति, परन्तु एतस्मिन् सन्दर्भे अर्थात् अवधानकला सन्दर्भे आसक्तिः भवति चेत् आत्मशक्तिः संवर्धिता भवति। यथा बहवः विषयाः रामकृष्ण महोदयैः कथिता तत्र उपस्थापिताः सन्ति। कथं तावत् अवधानकलायां गुणवत्तां संवर्धयितुं के उपायाः अस्माभिः चिन्तनीयाः। केवलम् अवधानकला स्यात् वा अवधानं कुत्रापि अस्माभिः आयोजनीयम् इति मनीषा न करणीयम्। तदर्थं पर्याप्तः समयः एवं उत्तमरूपेण पृच्छकाः, समुचितवातावरणं तथा स्यात्, दर्शकाः, श्रोतारः, अर्थात् गुणवत्तां संवर्धयितुं ये अंशाः अत्यन्तरूपेण अपेक्षिताः वर्तन्ते तेषु अपि अस्माभिः विशेषरूपेण अवधानं देयं भवति। एतैः पूर्वम् आदौ आरम्भे एव एतैः उपस्थापितमस्ति। एवं तदानीम् एव अवधानकला संवर्धिता भवति। यथा उक्तं, नित्यम् अध्ययनं स्यात्। अध्ययनम् अन्तरा एषा कला जीवितुं न शक्नोति। एषा कला मुख्यतः भारते दक्षिणप्रान्ते एव जीवति इति वयं जानीमः। न इतरप्रान्तेषु एषा कला जीवति वा द्रष्टुं नैव शक्यते। केवलं दक्षिणप्रान्ते कलायां महती प्रीतिः वर्तते। एवं सेवकाः अपि सन्ति।
ये तावत् अवधानिनः ये वर्तन्ते ते नित्यं सेवन्ते कलाम् एनां च। अतः अध्ययनं निरन्तरं स्यात्। यथा उक्तं कदि नित्यं काव्यं न रचयति, पद्यं न रचयति, तर्हि कदाचित् अवधानकला सन्दर्भप्रसङ्गे कदाचित् तस्य श्रीः भवितुं नार्हति, तस्य विजयं भवितुं नार्हति। अतः नित्यम् अध्ययनं स्यात्। एवं यदा अवधानकला प्रदर्श्यते तदानीं स्यात् विशेषरूपेण अपि कथितम् अवलोकनम्, ऑब्जर्वेशन। विशेषरूपेण अवलोकनं कर्तुं स्यात् काचित् क्षमता। एवं तेन सह धारणाशक्तिः, तेन सह धारणाशक्तिः अपि स्यात्। स्मृतौ विषयान् ग्रहीतुं, स्मृतौ विषयान् स्थापयितुं यदि शक्तिः नास्ति तर्हि अवधानकलायाः विकासः भवितुं न अर्हति। अतः तदपि स्यात्। एवम् अपि कथितम् अन्यत् एकं नावीन्यं। नावीन्यं स्यात् सर्वथा। कुतः कलायाः प्रदर्शनेन यथा श्रोतारः आनन्दिताः भवन्ति वा आनन्दम् अनुभवन्ति, तदर्थं किञ्चित् नावीन्यं तेन प्रदर्शनीयं। यदि पृच्छकाः तथा नावीन्यं प्रदर्शयितुम् असमर्थाः सन्ति तर्हि स्वयमेव अयं तावत् अवधानी तत् प्रदर्शयेत्। यथा कानिचन उदाहरणानि, केचन दृष्टान्ताः अपि एतैः प्रदत्ताः सन्ति। एवं प्राश्निकानां, दर्शकानां, श्रोतॄणां समेषाम् एव समानरूपेण योगदानं स्यात् अस्याः कलायाः संवर्धनाय। विशेषरूपेण अवधानकलायाः संवर्धनाय निर्दिष्टरूपेण समयः अपेक्षते। यथा कथितं कि अवधानकला प्रदर्शनीया, अतः एकहोरात्मककाले भवन्तः प्रदर्शयन्तु, तथा भवितुं न अर्हति। तेन वास्तविककलायाः उन्मोचनं, वास्तविककलायाः परिप्रकाशः भवितुं न अर्हति। यावान् समयः अपेक्षते तावान् समयः सुतराम् अत्र देयः भवति। एवं बहवः विषयाः आचार्यैः रामकृष्णमहोदयैः उपस्थापिताः सन्ति। अयं कश्चन आरम्भः एव। अवधानकलायाः प्रोत्साहनाय भारतसर्वकारपक्षतः भारतीयज्ञानपरम्परामाध्यमेन अयं कश्चन आरम्भः। इतः परं एतादृशक्षेत्रे, विशेषरूपेण अवधानकलाक्षेत्रे, अवधानकला क्षेत्रेषु विशेषरूपेण ये संस्कृतविद्वांसः भवन्ति वा अवधानिनः भवन्ति, तेषां यथा स्यात् सम्मानं, तेषां यथा स्यात् आदरः, तेषाम् अवधानकलायाः यथा नित्यं वृद्धिः स्यात्, तदर्थं सर्वैः तावत् प्रयत्नः विधेयः। विशेषरूपेण संस्कृत विश्वविद्यालयैः तस्यां दिशि प्रयत्नः विधेयः, येन भारतीयज्ञानपरम्परायाः संरक्षणम् एवं संवर्धनं भवितुम् अर्हति इति उक्त्वा मह्यम् अवकाशं दत्तवद्भ्यः आयोजकेभ्यः मदीयान् धन्यवादान् वितीर्य विरमामि। नमस्कारः। अस्माकं विश्वविद्यालयस्य छात्रकल्याण अध्यक्षाः भवन्ति अस्माकम् आचार्याः राधागोविन्दत्रिपाठी महाभागाः। यथैव
अन्येषु विश्वविद्यालयेषु नृत्यकलाविभागः, चित्रकलाविभागः, सङ्गीतकलाविभागः, ललितकलाविभागः तथैव अग्रे अपि अस्माकं विश्वविद्यालये अवधानकलाविभागः ओपन् भवतु, यत्र अस्माकं छात्राः अपि तत्र नियुक्तिं प्राप्स्यन्ति, तेषां कलाप्रदर्शनमपि करिष्यन्ति, अन्यान् छात्रान् च प्रेरयिष्यन्ति। धन्यवादाः। अस्माकं ये अध्यक्षमहाभागाः सन्ति ते तेषां वचनेन अस्मान् उद्बोधितवन्तः इति कारणात् तेषां कृते धन्यवादपूर्वकं कृतज्ञतां प्रणामाञ्जलिपूर्वकं कृतज्ञतां च विनिवेदयामि। तथा च अस्य कार्यक्रमस्य ये आयोजकाः भवन्ति ते भवन्ति अस्माकम् अति प्रियतमाः भ्रातरः इति वयं तु भ्राता इति आह्वयामः आचार्याः सम्पदानन्दमिश्रमहाभागाः। तान् अनुरन्धे मञ्चोपरि आगत्य अस्माकम् अध्यक्षवर्यान् तथा अस्माकं मुख्यवक्तृवर्यान् च सन्मानयन्तु इति। अध्यक्षवर्यान् अपि सन्मानयन्तु। सत्रस्य अस्य सञ्चालकाः सन्ति अस्माकं प्रियतमाः साङ्ख्ययोगविभागस्य सहायकाचार्याः डॉक्टर तपन कुमार घड़ाई महोदयाः। तेषामपि सम्माननं कुर्वन्तु इति सम्पदानन्दमिश्रवर्याणां कृते सम्प्रार्थ्यते।